नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने आत्मनेपदी धातुओं के लृट् लकार के विषय में जानकारी प्राप्त की और साथ में लंग लकार के विषय में भी परिचय प्राप्त किया। आइए अब हम लंग लकार के विषय में कुछ और जानकारी प्राप्त करते हैं। नमस्कारः। नमस्कारः। संस्कृतभाषाशिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनपाठे लङ् लकाररूपाणि ज्ञातवन्तः। इदानीं तस्य एव पुनः स्मरणं कुर्मः। अहम् आरम्भे लिखामि। एकवारं वदामः। अभाषत अभाषत अभाषेताम् अभाषेताम् अभाषन्त अभाषन्त अभाषथाः अभाषथाः अभाषेथाम् अभाषेताम् अभाषध्वम् अभाषध्वम् अभाषे अभाषे अभाषावहि अभाषावहि अभाषामहि अभाषामहि। समीचीनम्। एतेषां वाक्यप्रयोगः कथं भवति इति वदामि, सावधानेन शृण्वन्तु। अभाषत, शिशुः वाक्यम् अभाषत। शिशु वाक्यम् अभाषेताम्। शिशवः वाक्यम् अभाषन्त। त्वं कथाम् अभाषथाः। यूवां कथाम् अभाषेथाम्। यूयं कथाम् अभाषध्वम्। अहं कथाम् अभाषे। आवां कथाम् अभाषावहि। वयं कथाम् अभाषामहि। एवं वाक्यानि वयमपि कर्तुं शक्नुमः। इदानीं भवतां सौलभ्याय अन्यदेकं फलकं पुरतः स्थापयामि, तद् दृष्ट्वा भवन्तः वाक्यानि वदन्तु। एतद् दृष्ट्वा भवन्तः वाक्यानि वदन्तु। भवती एकं वाक्यं वदतु। अकम्पत उपयुज्य। वृक्षः अकम्पत, वृक्षौ अकम्पेताम्, वृक्षाः अकम्पन्त। उत्तमं। भवती वदतु अग्रिमम्। त्वम् अकम्पताः, युवाम् अकम्पेताम्, यूयम् अकम्पध्वम्। भवती वदतु। अहम् अकम्पे, आवाम् अकम्पावहि, वयम् अकम्पामहि। उत्तमम्। एवमेव इतः परं विभिन्नानि आत्मनेपदरूपाणि स्वीकृत्य लङि वाक्यानि रचयामः। पक्षिणः वृक्षात् अडयन्त। स्पर्धायां बालकाः अस्पर्धन्त। सः देवम् अवन्दत। सः तत्र अशोभत। स तत्र अवर्तत। उत्तमम्। अहं शैत्ये अकम्पे। त्वं कुत्र अवर्तथाः। भक्तः तीर्थोदकम् असेवत। उत्तमम्। नौकाः समुद्रे अप्लवन्त। वधूः अलज्जत। इदानीम् अन्यविधम् एकम् अभ्यासं कुर्मः। भवतां सौलभ्याय एकं फलकं स्थापयामि। फलके वाक्यानि सन्ति। लटि वाक्यानि सन्ति, एतानि परिवर्त्य लङि वक्तव्यानि। यथा भिक्षुकः याचते, भिक्षुकः अयाचत, एतादृशानि रूपाणि भवद्भिः वक्तव्यानि। बालकः वन्दते, बालकः अवन्दत। नक्षत्रं शोभते, नक्षत्रम् अशोभत। सस्यं वर्धते, सस्यम् अवर्धत। निर्धनः कामयते, निर्धनः अकामयत। जानकीलालः यतते, जानकीलालः अयतत। कर्मकरः सेवते, कर्मकरः असेवत। कष्टम् एधते, कष्टम् अएधत। अत्रापि काचित् समस्या अस्ति, अनन्तरं विवरणं ददामि। पक्षी डयते, पक्षी अडयत। सा स्मयते, सा अस्मयत। रमेशः कम्पते, रमेशः अकम्पयत। दोषः, रमेशः अकम्पत। पुनः वदतु। रमेशः अकम्पत। छात्रः स्पर्धते, छात्रः अस्पर्धत। पिपीलिका म्रियते, पिपीलिका अम्रियत। उत्तमम्। एवमेव शिष्यः शिक्षते, शिष्यः अशिक्षत। लता सहते, लता असहत। समस्या जायते, समस्या अजायत। गौरी भाषते, गौरी अभाषत। एषा लज्जते, एषा अलज्जत। एतानि रूपाणि भवन्तः सम्यक् ज्ञातवन्तः। हमने अब तक जो अभ्यास देखा वह लट लकार से लंग लकार का परिवर्तन का अभ्यास था। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। लंग लकार स्थाने वयं तवत् प्रत्ययान्त रूपाणि उपयुज्य वाक्यानि वदामः, एतद्विषये जानन्त्येव। इदानीम् एकं फलकं स्थापयामि, तत्र तवत् प्रत्ययान्त रूपाणि सन्ति, तानि एव लङि परिवर्त्य भवन्तः वाक्यानि वदेयुः। यथा वाक्यानि सन्ति, भक्तः देवं सेवितवान्, परिवर्तितरूपं भक्तः देवम् असेवत, एवं परिवर्त्य वक्तव्यम्। भिक्षुकाः धनं लब्धवन्तः, भिक्षुकाः धनम् अलभत। अहं भीत्या कम्पितवान्, अहं भीत्या अकम्पे। अकम्पे, समीचीनं। तत्र अहम् इति यदि अस्ति तर्हि अकम्पे रूपमपि स्मर्तव्यम्। पुनः वदन्तु, अहं भीत्या कम्पितवान्, अहं भीत्या अकम्पे। वधूः लज्जितवती, वधूः अलज्जत। छात्राः गुरुं वन्दितवन्तः, छात्राः गुरुम् अवन्दन्त। सखी भाषितवती, सखी अभाषत। बालः मिष्टान्नं कामितवान्, बालः मिष्टान्नम् अकामयत। एते मतवत्यौ, एते अमन्येताम्। ते दुर्वार्तां श्रुत्वा शङ्कितवन्तः, ते दुर्वार्तां श्रुत्वा अशङ्कत। उत्तमम्। अहं सर्वं सोढवती, अहं सर्वम् असहे। समीचीनम्। छात्रौ स्पर्धितवन्तौ, छात्रौ अस्पर्धेताम्। रुग्णः खिन्नवान्, रुग्णः अखिज्जत। हम सब जानते हैं कि भूतकाल के अर्थ में भूतकृदंत का प्रयोग होता है। हमने अब तक जो अभ्यास किया उसमें भूतकृदंत के स्थान पर लंग लकार का प्रयोग किया गया था। एवमेव लङि उपसर्ग सहिते कथं रूपाणि भवन्ति इत्यपि पश्यामः। लङ् लकारे अडागमः अस्ति, अतः अजन्तधातूनां विषये विशेष अवधानम् आवश्यकम्। यथा एधते, एतस्य लङि रूपम् ऐधत, यतः अडागमः अस्ति तत्कारणतः वृद्धिसन्धिः भवति। ईक्षते ऐक्षत, ईहते ऐहत, ऊहते औहत। एतेषां प्रयोगे महती जागरूकता अपेक्षिता अस्ति। ऐधत, ऐक्षत, औहत आदि ऐसे कुछ विशेष प्रकार के रूप होते हैं। ऐसे रूपों के प्रयोग के समय हमें सावधानी बरतनी चाहिए। एवमेव उपसर्गसहित धातूनां लङि रूपं किञ्चित् विशिष्टतया भवति। अडागमः यदा भवति उपसर्गात् पूर्वं न भवति, उपसर्गात् अनन्तरं भवति इति कारणतः तद्विषये विशेषतया अभ्यासं कुर्मः। यथा प्रकाशते इत्यत्र उपसर्गः अस्ति, प्र इति उपसर्गः। तदा लङि कथं रूपं भवति इति अस्माकं जिज्ञासा। एतद्विषये विश्लेषणं कुर्मः। सर्वदा उपसर्गात् परं क्रियापदात् पूर्वम् अडागमः भवति। परस्मैपदिनां लङ्लकारपाठनसमये एतद्विषये वयं ज्ञातवन्तः एव, तथापि पुनस्मरणं कुर्मः। प्रकाशते इदानीम् अडागमः प्र इत्यस्मात् परं, काशते इत्यस्मात् पूर्वम्। भवति समग्रं रूपं प्र अ यदा योजयामः सवर्णदीर्घसन्धिः प्राकाशत इति रूपं भवति। प्रकाशते लटि, प्राकाशत लङि रूपं भवति। एवमेव अन्यस्य आत्मनेपदि धातोः विश्लेषणं कुर्मः। संभाषते उपसर्गसहितः आत्मनेपदि धातुः। संभाषते उपसर्गसहितः आत्मनेपदि रूपम्। अत्र अडागमः लङि भवति, उपसर्गः सम्, सम् इति उपसर्गः इत्यस्मात् परम् अडागमः, एतस्य अनन्तरं भाषते। सम् अ यदि संयोजयति सम, अग्रे भाषत, आहत्य संभाषते इत्यस्य समभाषत इति लङि रूपं भवति। एवं महती जागरूकता अपेक्षिता अस्ति। इदानीम् अन्यम् एकं रूपं पश्यामः। अनुवर्तते इति अस्ति। एतस्य किञ्चित् सूक्ष्मबुद्ध्या अवलोकनीयम्। अनु इति उपसर्गः अस्ति, वर्तते इति क्रियापदम् अस्ति। तर्हि अडागमः कुत्र भवति, सन्धिः कः भवति, एतस्य किञ्चिदिव चिन्तनं कुर्मः। सौलभ्यार्थं कृष्णफलके लिखित्वा दर्शयामि। अनुवर्तते, वर्तते इत्यस्य अवर्तत इति जानन्त्येव। अनु अवर्तत, अन्ववर्तत। एवं अनुवर्तते इत्यस्य लङि रूपम् अन्ववर्तत। एवं भवन्तः उपसर्गसहितस्य आत्मनेपदि धातोः लङि रूपकरणसमये जागरूकतां सम्यक् वहन्तु। इदानीं भवती उपसर्गसहितधातोः एकं प्रयोगं करोतु, लङि करोति वा? अस्तु, करोमि। आकाशे चन्द्रः व्यद्योतत। भवान् वदतु। इदानीं वातावरणं पर्यवर्तत। उत्तमं। भवन्तः आत्मनेपदी धातोः लङ्लकाररूपाणि सम्यक् ज्ञातवन्तः, वाक्यानि अपि कर्तुं समर्थाः जाताः। लंग लकार में जो अटागम होता है वह धातु से पहले ही होता है, अतः हमें ऐसे प्रयोगों के समय में भी सावधानी बरतनी चाहिए। उपाधिभिः सन्ततः सङ्गतोऽपि न हि स्वभावं विजहाति भावः। उपाधिभिः सन्ततः सङ्गतोऽपि न हि स्वभावं विजहाति भावः। आजन्मयोन्मज्जति दुग्धसिन्धौ, आजन्म योन्मज्जति दुग्धसिन्धौ, तथापि काकः किल कृष्ण एव, तथापि काकः किल कृष्ण एव। उपाधिभिः सन्ततः सङ्गतोऽपि न हि स्वभावं विजहाति भावः। आजन्मयोन्मज्जति दुग्धसिन्धौ, तथापि काकः किल कृष्ण एव, तथापि काकः किल कृष्ण एव। श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। यत्किमपि वस्तु स्वकीयं भावं कदापि न त्यजति। दीर्घकालं यस्य कस्यापि वस्तुनः सम्बन्धे तद्वस्तु स्थापयामः चेदपि स्वभावं न जहात्येव। यथा काकस्य वर्णं वयं जानीमः, काकस्य वर्णः कृष्णः। यदि काकः स्वकीयः वर्णः श्वेतः भवतु इति इच्छन् क्षीरसागरे निमज्जति, आजन्म निमज्जति चेदपि तस्य वर्णः कदापि श्वेतः न भवति, सदा कृष्णः एव। एवमेव मूर्खाणां स्वभावः मूर्खता, कदापि ते मूर्खतां न त्यजन्ति। सज्जनानां सम्पर्के निरन्तरं स्थापयामः चेदपि ते कदापि सौजन्यं न प्रकटयन्ति, सदा मूर्खत्वमेव प्रकटयन्ति। सुभाषित का अर्थ, किसी वस्तु को दूसरी वस्तु के साथ रखने पर भी उसके स्वभाव में परिवर्तन नहीं होता है। जैसे कि कौवे को दूध के समुद्र में दीर्घ काल तक डुबाए रखने पर भी वह काले ही रंग का रहता है। इदानीम् अहम् एकां कथां वदामि। सम्राजः अशोकस्य जन्माचरणप्रसङ्गः। सर्वे नृपाः आगताः सन्ति। महाराजः घोषणां कृतवान्, अत्युत्तमस्य राज्ञः उपायनं ददामि इति। महाराजः अशोकः एकैकं नृपम् आहूय राज्यविषये पृष्टवान्। एकैकोऽपि नृपः स्वराज्यविषये उत्साहेन वर्णितवान्। उत्तरराज्यस्य एकः नृपः वदति, भोः महाराज, अस्मिन् वर्षे मम राज्ये सुवृष्टिः अस्ति, तत्कारणतः सस्यसमृद्धिः यथेष्टम् अस्ति, अतः अहं करशुल्कम् एतस्मिन् वर्षे अधिकं स्थापयिष्यामि, एतेन मम कोशागारे यथेष्टं धनसमृद्धिः भविष्यति। मन्त्रिणः अपि तादृशीं सूचनामेव दत्तवन्तः इति वदति। अन्यः दक्षिणराज्यस्य नृपः वदति, मम राज्ये एतस्मिन् वर्षे सुवर्णरूपेण शुल्कं सङ्गृहीतवन्तः, अतः गतवर्षस्य अपेक्षया एतस्मिन् वर्षे मम राज्ये कोशागारे द्विगुणितं सुवर्णम् इदानीमेव सङ्गृहीतम् अस्ति, अतः मम बहु सन्तोषः अस्ति इति वदति। पूर्वराज्यस्य नृपः वदति, भोः महाराजा, अस्माकं राज्यस्य सीमाप्रदेशे केचन दुष्टाः आसन्, तेषाम् उपरि आक्रमणं कृत्वा तेषां धनं सम्पदं सर्वं वयं स्वायत्तीकृतवन्तः, कोशागारे तत्सर्वं योजितवन्तः, अतः अस्माकं राज्यस्य कोशागारे द्विगुणितं धनं सङ्गृहीतमस्ति। कस्यापि शत्रुराजस्य आक्रमणार्थं धैर्यं न भवति, तावत् सामर्थ्यम् अस्माकं राज्यस्य अस्ति इति। पश्चिमराज्यस्य नृपः वदति, अस्माकं सर्वकारीये क्षेत्रे बहवः कर्मकराः सन्ति, एतस्मिन् वर्षे तेषां वेतनं न्यूनीकृतवन्तः, तत्कारणतः कोशस्य व्ययः न्यूनः जातः, कोशागारे धनं यथेष्टं सङ्गृहीतमस्ति, अतः अस्माकं सामर्थ्यम् अधिकं जातमस्ति इति। अन्ते मगधराजः अत्यन्तं दीनभावेन वदति, महाराज, यथा एते अन्ये नृपाः वर्णितवन्तः तथा मम कोशागारे धनं यथेष्टं नास्ति, गतवर्षे यावदासीत् तस्य अपेक्षया धनं न्यूनं जातमस्ति। तदा अशोकमहाराजः पृष्टवान्, किमर्थं तथा जातं? तदा मगधराजः वदति, अस्माकं राज्ये कर्मकराणां व्यवस्थादृष्ट्या बह्व्यः योजनाः स्वीकृताः, तेषां वेतनं किञ्चित् अधिकं कृतं, तेषां वसतिव्यवस्थादृष्ट्या अपि साहाय्यं कृतम्, एतेन ते तुष्टाः प्रामाणिकतया कार्यं कुर्वन्तः सन्ति। एवमेव विद्यार्थिनः सन्ति, तेषां विद्याभ्यासः सुलभतया भवतु इति वयं विविधव्यवस्थाः कृतवन्तः, वसतिनिलयं कृतवन्तः, तेषाम् उचितभोजनव्यवस्थामपि कृतवन्तः। एतत् कारणतः व्ययः अधिकः जातः। तावदेव न, वासार्थिनां कृते यात्रिणां निमित्तं धर्मशाला निर्मिता, निर्धनछात्राणां निमित्तं विद्यालयस्य व्यवस्था कृता, निर्धनानां रुग्णानां कृते शुल्करहितचिकित्सा व्यवस्था कृता, कूपसरोवरादीनां निर्माणं कृतं निर्धनानां कृषिकाणां रक्षणाय। एवं महान् व्ययः कृतः अस्ति। एतत् कारणतः कोशागारे धनं न्यूनं जातम् इति। तदा अशोकः सन्तुष्टः, सः तं नृपम् आलिङ्ग्य वदति, पश्यन्तु भोः, एषः प्रजानां हिते एव स्वराज्यस्य हितं दृष्टवान्। एवं प्रजाः यदि सन्तुष्टाः भवन्ति तर्हि एव राज्यं समृद्धमित्यर्थः, राज्यमपि सुरक्षितं भवति। एवं भवन्तः अपि स्वराज्यं परिपालयेयुः इति सन्देशः मगधराजेन दत्तः अस्ति। अतः एतस्मिन् वर्षे अत्युत्तमराज्यप्रशस्तिः मगधमहाराजाय एव इत्युक्त्वा लक्षाधिकसुवर्णनाणकानि उपायनीकृतवान्। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। अब हम इस पाठ को यहीं समाप्त करते हैं। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद। Thank you.